श्रीमद वाल्मीकि रामायणम युद्ध कांडम अष्ट पंचाश सर्ग तत प्रहस्त निर्यात दृष्ट उवाच सस्मित रामो विभीषण मरिंद सुमहाकायो बलेनमहतावृतः आगच्छति महावेगः वृत रूप बल आचक्षवे महाबाहो वीरव निशाचर राघवस्व श्रुवा प्रत्युवाच विभीषण येत सेनापति प्रहस् सेनापति प्रहस्तो नाम राक्षसा लंकाया राक्षसेंद्र से भागबल वीर्यवान् सुप्रख्यातपराक्रमः सुप्रख्यात ततः प्रहस्तं निर्यान्तं पराक्रमं गर्जन्तं सुमहाकायम् राक्षसैरभिसंवृतं ददर्शमहती सेना वानराणां बलीयसाम् अभिसञ्जात घोषाणां खड्गशत् खड्गशतयुष्टिशूलाश बाणानि सुसलानि च गदाश परिगा प्रासा निविदाश परश्व धनुंषि चि धनुंषि च विचित्राणि राक्षसानां जयैषिणां प्रगृहीतान्य राजन्त वानरानभि धावताम्

बहवो राक्षसा युद्धे बहून वानर पुंगवान वानरा राक्षसा शापी निजत निजदनुर बहवो बहुन शूले प्रमतिता के चित के चित परमायुधे परिगैराहता के चित के चित चिन्ना पुनक के पतिता जगती

नर चापी संकृद्य राषसौत पाद गिरीशृंगे संपीठा वसुदातले वज्रस्पर्शत वज्रप स्पर्शत तलस्त मुष्टिभिशा वमन शो नितेब्यो विशीर्णवद आर्त स्वनतां सिंहनादं च नर्दतां बभूवतु मुलशब्दो हरीणां रक्षसामपि वानरा राक्षसा क्रुद्धा वीरमार्गमनुव्रताः विवृत्तवदना क्रूरा शक्रु कर्माण्य भीतव नरान्तकुम्भहनोर्महासमुन्नतः प्रहस्तसचिवा सर्वे जग्नुर्वनौक निपततां शीघ्रं निघ्नतां चापि वानरान् नरान् विविधो गिरिशृङ्गेण जघानैकं नरान्तकं दुर्मुख पुन पुनरुत्थाय कपिः सविपुलद्रुमं राक्षसं क्षिप् मुन्नतमपोथयत् जाम्बवान् सुसुसङ्क्रुद्धः प्रगृह्य महतीं शिलां पातयामास तेजस्वी महानादस्य वक्षसि अतः कुम्भनुस्तत्र तारेणासाद्य वीर्यवान् वृक्षेण महता सद्यः प्राणान् सन्त्यजय जयद्रणे अमृष्यमस्तकर्म प्रहस्तो रतमाश्रित चकार कदनम घोरम धनुष्पाने वनौकसा आवर्त इव संज्ञे सेनोरुभ उभयोस्तदा क्षुभित

हृदिरोगेण प्रच्छन्ना संप्रकाशते सञ्चन्ना माधवे मासि पलाशैरिव पुष्पितैः हतवीरौघवा वप्रां तु भग्नायुधमहाद्रुमां शोणि शोणितौ गमहातोयां यमसागरगामिनीं यकृत्लीह महापङ्कां विनिकीर्णान्तैवय शिरोमीनाम् अङ्गा वयमवशाद्वशाद्वलां गृध्रसं गृद्रसं हंसवराकीर्णां खड्गसारसमे ससेवितां मेधेन समाकीर्णाम् आवर्तस्वननिस्वनाम् पुरुष दुस्तारां युद्धभूमिमयीं नदीं नदी विवनापाये हंस राक्षसा कपिमुख्यास्ते

अश्रेष्ठो निकृ विक्रुष्य परमाहवे नीलाय वस्रजस्नद्वा वस्रजद्वा नान प्रहस्तो वाहि निपत्ति ते प्रेत्य विक्ष, विक्षिका नीलं विनिर्विद्य समाहिता महिम जगमुर महावेगा रोषिताय वपन्नगा नीलशरेि रबिहतो निशितै निशितैर्ज्वलनोपमैः सतं परमदुर्दर्श मापतन्तं महाकपिः प्रहस्तं ताडयामास वृक्षमुत्पाट्य वीर्यवान् सत्स्यतेनाभिहतः क्रुद्धो नर्दन् राक्षसमुपुङ्गवः ववर्ष शरवर्षाणि प्लवङ्गानां च मूपतौ नगणानेव राक्षसस्य दुरात्मनः अपारयन् वारयितुं प्रत्यागृह्णान् निमीलितः यथैव गोविश् गो गोफशो गो वर्षं शारदं शीघ्रमागतम् एवमेव प्रहस्तस्य शरवर्षान् दुरासदान् निमीलिताश् निमीलिताक्षः सहसा नीलसेः दुरासदान् रोपितशरवर्षेण शालेन महता महान् प्रजगानहयान् नीलः प्रहस्तस्य महाबल तनो रोषपरीता दुज तरसा नीलो पुनः विधनु सकृतस्तेन वाहिनी पति प्रगृह्य सुबल घोरम स्यना पुप्लुवे दाऊब वाहिनी मुख्यौ जातवैरौ तरस्विनौ स्थितौ क्षतजसिक्ताङ्गौ प्रभिन्नाविव कुञ्जरौ पुल्लिकन्तौ सुतीक्ष्णाभिर्दंष्ट्राभिर् अरितरेन्तरं तरेतरं सिंहशार्दूलसदृशौ सिंहशार्दूलचेष्टितौ विक्रान्तविजयौ वीरौ समरेष्वनिवर्तितौ काङ्क्षमाणौ यशः प्राप्तुम् रुद्रवासवयोरिवः आजघान तदा नीलं ललाटे सुम सुसले मुसलेन सह प्रहस्तः परमायत्तस्ततः शुश्रावशोणितम् ततः शोणित दिग्धागः प्रगृह्य च महातरुं प्रहस्तस्यो रसी क्रुद्धो विससर्ज महाकपिः तमचिन्त्य प्रहारं त प्रगृह्य सुबमुसलं मह अभिधुद्राव बलिनं बला नीलं प्लवङ्गमम् तमु ग्रेवेगं संकंतम् मापतंतम् महाकपि हि महावेगो महाशिलाम तस्य युद्धाभिकामस्य मृदेशु मलपो योदिनाम् प्रहस्तस्य शिलाम नीलो मूर्धनितूर्नमपातयत नीले न कपि मुक्ये न विमुक्ता महती शिला विभेदबहुधा गो पुरा प्रहस्तस्य शिरस्तदा स गता मु गता सु गता सु गतशीक्रो गतसत्त्वो गतेन्द्रियः पपात सहसा भूमौ छिन्नमूल इव विभिन्न विभिन्नशिरसस्तस्य बहुशुश्रावशोणितम् शरीरादपि सुस्राव गिरे प्रस्रवणो यथा हते प्रहस्ते नीलेन तदकम्प्यं महाबलं राक्षसानां हृष्टानाम् अलङ्कामभि जगामः जगामः अनशोक थातुं निहते वाहिनीपतौ। सेतुबन्धं समासाद्य विशीर्णं सलिलं यथा हते तस्मिन् च मुमुख्यो राक्षसास्ते निरुध्यमाः रक्षः पतिगृहं गत्वा ध्यानमुक् ध्यानमृकत्वमागताः प्राप्ता शोकर्णवम तीव्रम विसंज्ञा इव ते ततस्तु नीलो विजयी महाबलः प्रशस्यमान सुकृतेन कर्मणा समेत्य रामेण स लक्ष्मणेन प्रहृष्ट रूपस्तु बबवयुतपः इत्याशे श्रीमद् युद्ध कांडे अष्ट पंचाश्त सर्ग